वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतवान्। अहं पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये हैदराबाद नगरस्थे अहं संस्कृताचार्यः अस्मि। अद्य दाधाग्वधाप् इति सूत्रस्य द्वितीयम् अंशं स्वीकृत्य मया अध्याप्यते। अस्य पाठस्य मुख्याः अंशाः एते भवन्ति। पूर्वस्मिन् पाठ्यांशे शिदर्थं घुसंज्ञायां प्रकृतिग्रहणं न कर्तव्यम् इति प्रतिपादितं। तत्र आवश्यकता नास्ति इति। एवं विकृतार्थमपि प्रकृतिग्रहणं न कर्तव्यम् इति प्रतिपाद्यते। विकृतार्थमित्युक्तौ प्रणिदाता प्रणिधाता इत्यादौ दो अथवा दे इत्यत्र आत्वे कृते सम्पन्नः यः दा स्वरूपः तस्य घुसंज्ञा सिद्ध्यति वा कथं वा सिद्ध्यति इति विचारे प्रवृत्ते सति तत्र विकृतस्वरूपं किल कथं भवति, एवं प्रणिधाता इत्यत्रापि विकृतस्वरूपं किल कथं भवति इति विचारे प्रवृत्ते एवं प्रतिपाद्यते अस्मिन् पाठ्यांशे विकृतार्थमपि प्रकृतिग्रहणं न कर्तव्यम् इति। गामादाग्रहणेषु अविशेषः इति लक्षणप्रतिपदोक्तपरिभाषायाः अपवादः प्रतिपाद्यते। अनन्तरं समानशब्दप्रतिषेधः प्रणिधारयति प्रणिधारयति इति विषयः प्रस्तूयते। समानशब्दप्रतिषेधः अर्थवद्ग्रहणात् इति वार्तिकम् उपपाद्यते। अनुपसर्गाद्वा इति अपरं वार्तिकम्। एवं प्रणिदापयति प्रणिधापयति इत्यादौ घुसंज्ञा सिद्ध्यति वा इति आशंकां कृत्वा यदागमन्यायेन तत्र घुसंज्ञा सिद्ध्यति इति प्रतिपाद्यते। अन्ते नित्येषु शब्देषु आगमशासनम् उपपद्यते इत्यपि विव्रियते। इदानीम् अस्य पाठ्यस्य उपोद्घातः मया उच्यते। भवतां सौकर्याय तत्र संग्रहेण ते विषयाः मया प्रतिपाद्यन्ते। इदं स्मरन्तु। पूर्वस्मिन् पाठ्यांशे शिदर्थं घुसंज्ञायां प्रकृतिग्रहणं कर्तव्यम् एवं विकृतार्थं प्रकृतिग्रहणं कर्तव्यम् इति प्रतिपादितं वर्तते। अनन्तरं शिदर्थं प्रकृतिग्रहणं नावश्यकम् इत्यपि प्रतिपादितं। तत्र नेर् गद नद पत पद घुप्रकृतिमा इति न्यासं कृत्वा तत्र शिदर्थं प्रकृतिग्रहणं नावश्यकमिति प्रतिपादितं वर्तते। तर्हि विकृतार्थं प्रकृतिग्रहणं कर्तव्यं वा इति एकं वारम् अस्माभिः आलोचनीयम्। दो अवखण्डने देङ् रक्षणे इति आभ्यां धातुभ्यां तृच् प्रत्यये आदे च उपदेशेषिति इति सूत्रेण आत्वे प्रणिदातृ इति जाते। एवं धेट् धातोः तृच् प्रत्यये तत्रापि आदे च उपदेशेषिति इति सूत्रेण आत्वे प्रणिधातृ इति जाते। यद्यपि दारूपं वर्तते धारूपमपि वर्तते, परन्तु लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया अनयोः दा धारूपयोः लाक्षणिकत्वात् कथं घुसंज्ञायां ग्रहणं सिद्ध्यति इति आशंका वर्तते। तादृश आशंकावारणार्थं प्रकृतिग्रहणं कर्तव्यमेव इत्यपि पूर्वपक्षः वर्तते। इदानीम् अयं सिद्धान्तः उच्यते
विकृतार्थमपि प्रकृतिग्रहणं न कर्तव्यम् इति। कुतः इत्युक्तौ कथं प्रणिधाता प्रणिधाता इत्यत्र घुसंज्ञा न सिद्ध्यति तस्माभिरुक्तं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया। तस्याः परिभाषायाः गामादाग्रहणेषु अविशेषः इति अपवादः अस्ति। गा मा दा एतेषु विषये लक्षणप्रतिपदोक्तपरिभाषा न प्रवर्तते इति। दा इत्युक्तौ धा अपि गृह्यते इति अस्माभिः भावनीयम्। एवञ्च दाधा विषये लक्षणप्रतिपदोक्तपरिभाषा न प्रवर्तते इति कृत्वा तत्र प्रतिपदोक्तस्यापि ग्रहणं लाक्षणिकस्यापि ग्रहणं न दोषः इति अस्माभिः चिन्तनीयम्। अतः विकृतार्थमपि प्रकृतिग्रहणं न कर्तव्यम् इत्यागतम्। अनन्तरं प्रणिधारयति प्रणिधारयति इत्यत्रापि द्रुधातोः ध्रुधातोश्च णिचि अचोणिति इति वृद्धौ निजन्तात् लटि तिपि शपि गुणे अयादेशे प्रणिधारयति प्रणिधारयति इति रूपे भवतः। पश्यन्तु अत्रापि दाधारूपयोः सद्भावात् यदि दाधाघ्वदापि सूत्रेण घुसंज्ञा स्यात् तर्हि नेर्गदनद पतपदेत्यादि सूत्रेण नेह नकारस्य नत्वं स्यात्। अतः तद्वारणाय समानशब्दप्रतिषेधः इति वार्तिकं प्रवृत्तं। ये समानशब्दाः वर्तन्ते धारयति धारयति इत्यादौ दाधा स्वरूपाः ये शब्दाः वर्तन्ते तेषां घुसंज्ञा प्रतिषेधाय समानशब्दप्रतिषेधः इति वार्तिकम् आरब्धव्यम् इति। अनन्तरं वार्तिकं वर्तते समानशब्दाप्रतिषेधः अर्थवद्ग्रहणात् इति। प्रणिधारयति प्रणिधारयति इत्यादौ ये समानशब्दाः वर्तन्ते तेषां घुसंज्ञा प्रतिषेधः नावश्यकः। कुतः अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषया वारणात्। तत्र प्रणिधारयति प्रणिधारयति इत्यादौ ये दाधा शब्दौ स्तः ते अर्थवन्तौ न स्तः। तत्र दार् धार् इति शब्दयोरेव अर्थवत्वं, तत्र दारूपस्य धारूपस्य च अर्थवत्वं नास्ति इति एकं समाधानम् अस्मिन् पाठ्यांशे उच्यते। अनुपसर्गाद्वा इति अपरं समाधानमपि उच्यते। तत्र दा स्वरूपं प्रति धा स्वरूपं प्रति यदि उपसर्गत्वं भवति प्रा इत्यस्य तदानीमेव नेहनस्य णत्वं भवति नेर्गदनदे इत्यादि सूत्रेण। अत्र दार्निरूपितोपसर्गत्वं धार्निरूपितोपसर्गत्वमेव अस्ति, न तु दाधानिरूपितोपसर्गत्वम्। अतोपि अत्र नेहनत्वं न भवति इति अस्माभिः भावनीयम्। अनन्तरम् अस्मिन् पाठ्यांशे एका आशंका क्रियते। प्रणिधापयति प्रणिधापयति इत्यादौ दाधातोः धाधातोश्च णिचि कृते अर्तिह्रि व्लीरि क्नूयि क्ष्माय्यातां पुङ्णौ इति सूत्रेण पुगागमे प्रणिदापि प्रणि तथा नास्ति प्रणिदापि प्रणिधापि इति जाते निजन्तात् लटि तिपि शपि गुणे अयादेशे प्रणिदापयति प्रणिधापयति इत्यवस्थायाम् अत्रापि धाप् रूपस्यैव अर्थवत्वात् दाधा स्वरूपयोः अर्थवत्वाभावात् कथं वा नेहनत्वं भवति इति आशंका वर्तते। तत्र यदागमन्यायेन समाधानम् उच्यते। यदागमास्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति। दा धातोः पुगागमः दाप् दाप् दास्वरूपेण गृह्यते। धा धातोः पुगागमः धाप् इति धाप् इत्यपि धारूपेण गृह्यते। अतः नास्ति दोषः। अन्ते यमाशंका कृता नित्येषु शब्देषु आगमशासनं घटते वा इति। यतः व्याकरणशास्त्रे नित्याः शब्दाः ते च
कूटस्थैः अविचालिभिः भवितव्यं। तत्र यदि आगमः क्रियते तर्हि उपजनः सः भवति। कथम् आगमे कृते शब्दनित्यत्वं सिद्धं भवति इति आशंकां कृत्वा तत्र आदेशास्तर्हि मे भविष्यन्ति, अनागमकानां सागमका आदेशाः इति समाधानम् अन्ते वर्तते। तदपि अस्मिन् पाठ्यांशे मया विव्रियते। इदानीम् इदं प्रतिपाद्यते विकृतार्थेनापि नार्थः इति। इदानीम् इदं विव्रियते प्रणिदाता प्रणिधाता इत्यादौ घुसंज्ञासिद्ध्यर्थमपि दाधाघ्वदापिति सूत्रे प्रकृतिग्रहणं नावश्यकमिति मया विव्रियते। इतः प्राक् किमुक्तं? दो अवखण्डने देङ् रक्षणे इत्यस्मात् धातोः प्रा नि इत्युपसर्गद्वय पूर्वकात् नुल् तृचौ इति सूत्रेण तृच् प्रत्यये आदेश उपदेशेषिति इति सूत्रेण आत्वे प्रा नि दातृ इति जाते। अस्य दारूपस्य विकृतत्वात् लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणात् अस्य घुसंज्ञा शास्त्रे अग्रहणात् घुसंज्ञा न सिद्ध्यति। अतः अत्र घुसंज्ञा सिद्ध्यर्थं प्रकृतिग्रहणं कर्तव्यम् इति इतः प्राक् प्रतिपादितं वर्तते। एवं धेट् पाने इत्यस्मात् प्राणी इत्युपसर्गद्वयपूर्वकात् धातोः तृच् प्रत्यये आदेश उपदेशेषिति सूत्रेण आत्वे प्रा नि धातृ इति जाते। अत्रापि धारूपस्य लाक्षणिकत्वात् लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषया अस्य लाक्षणिकस्य ग्रहण असंभवात् अत्रापि घुसंज्ञा सिद्ध्यर्थं दाधाघ्वदापिति सूत्रे प्रकृतिग्रहणं कर्तव्यमिति इतः प्राक् प्रतिपादितं। परन्तु वस्तुतः विकृतार्थेनापि प्रकृतिग्रहणं न कर्तव्यमिति इदानीं प्रतिपाद्यते। इतः प्राक् किमुक्तं? लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति इतः प्राक् उक्तं। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषायाः बाधिका अन्या परिभाषा वर्तते गामादाग्रहणेष्वविशेषः इति। गा मा दा एतेषु विषये लक्षणप्रतिपदोक्तपरिभाषा न प्रवर्तते। दा इत्युक्तौ धा इत्यस्यापि ग्रहणं वर्तते इति भवद्भिः चिन्तनीयम्। लक्षणप्रतिपदोक्तपरिभाषायाः बाधकत्वे किं ज्ञापकमित्युक्तौ दैपः धातोः पित्वमेव ज्ञापकम्। पश्यन्तु, दाधाघ्वदापिति सूत्रे दारूपाणां धारूपाणां च घुसंज्ञा विहिता दाब्दैपोर्विना इति तत्र उक्तम्। तत्र दैपः पित्वात् तत्र अदापिति घुसंज्ञा प्रतिषेधः सिद्ध्यति इति भवद्भिः आलोचनीयम्। तत्र दैप् इति धातुः यदि पठ्यते आत्वे कृते दाप् भवति, अदाप् इति घुसंज्ञा प्रतिषेधः तत्र प्रवर्तते इति। इदानीम् इदं चिन्तयन्तु, दैप् धातोः आत्वे दाप् भवति, दारूपं वर्तते, सत्यं, परन्तु लाक्षणिकं तत्। लाक्षणिकत्वे तत्र लक्षणप्रतिपदोक्तपरिभाषया घुसंज्ञायाः प्राप्तिरेव नास्ति। घुसंज्ञायाः वारणार्थम् अदापिति प्रतिषेधसिद्ध्यर्थं दैपः पित्वं व्यर्थं सत् इदं ज्ञाप्यते गामादाग्रहणेष्वविशेषः इति।
नाम गामादाग्रहणेषु लाक्षणिकानां ग्रहणम् एवं प्रतिपदोक्तानामपि ग्रहणम् इति। एवञ्च दैपः आत्वे दाप् दारूपत्वे स्थिते अत्रापि घुसंज्ञा प्राप्ता सा च घुसंज्ञा अदाप् इति निषेधेन वार्यते। एवञ्च यदा लक्षणप्रतिपदोक्तपरिभाषायाः बाधिका गामादाग्रहणेषु विशेषः इति परिभाषा पठिता तदानीं प्रणिदाता प्रणिधाता इत्यादौ लाक्षणिकविषयेपि लाक्षणिकदारूपविषये लाक्षणिकधारूपविषयेपि दाधाघ्वदापिति सूत्रेण घुसंज्ञा सिद्धेः विकृतार्थेनापि प्रकृतिग्रहणं न कर्तव्यम् इति सिद्धम्। प्र नि इति उपसर्गद्वयपूर्वकात् दृङ् आदरे धृङ् अवस्थाने इति आभ्यां धातुभ्यां हेतुमतिचायि सूत्रेण णिचि अचो इणिति इति सूत्रेण वृद्धौ प्रानिदार्इ प्रानिदारि इति जाते निजन्तात् लटि तिपि शपि गुणे अयादेशे प्रणिधारयति प्रणिधारयति इति रूपे स्तः। इदानीम् इदं पश्यन्तु प्रणिदार् प्रणिधार् इत्यत्रापि दारूपस्य धारूपस्य च सत्वात् अत्र दाधाघ्वदापिति सूत्रेण घुसंज्ञा कुतो न भवति इति आक्षेपः वर्तते। घुसंज्ञायां को दोषः? घुसंज्ञायां सत्यां नेर्गदनद पतपदेत्यादि सूत्रेण नेह नकारस्य णत्वापत्तिः। अतः प्रणिधारयति प्रणिधारयति इत्यादौ दाधा रूपाणां घुसंज्ञा प्रतिषेधार्थं समान शब्द प्रतिषेधः इति वार्तिकं प्रवृत्तम्। इदमपि भवद्भिः आलोचनीयम्। अत्र दाधा शब्दौ अर्धवन्तौ इति भवद्भिः आलोचनीयम्। एवञ्च समान शब्द प्रतिषेधः इति वार्तिकं यदा प्रवृत्तं तदा प्रणिधारयति प्रणिधारयति चत्र घुसंज्ञा वार्यते। ये स्वतः सिद्धाः आकारान्ताः दाधा धातवः एवं ये कृतात्वाः दाधारूपाः धातवः तैः ये समान शब्दाः प्रणिधारयति प्रणिधारयति इत्यत्र वर्तमानाः तेषां दाधारूपाणां घुसंज्ञा प्रतिषेधः वक्तव्यः इति वार्तिकम् आरब्धम्। समान शब्द प्रतिषेधः अर्थवत् ग्रहणात् इति समाधानवार्तिकम्। समान शब्दानां प्रतिषेधो न वक्तव्यः इति। प्रानि इति उपसर्गद्वयपूर्वकात् दृङ् आधरे धृङ् अवस्थाने इति आभ्यां धातुभ्यां णिचि दार् धार् इति रूपे संपन्ने तत्र दारूपस्य धारूपस्य च दाधाघ्वदापिति सूत्रेण घुसंज्ञा प्रतिषेधः वक्तव्यः इति उक्तं किल। प्रतिषेधः नावश्यकः इति इदानीं प्रतिपाद्यते। तत्र दार्गत धार्गत धादा स्वरूपयोः अर्धवत्वमित्युक्तं। कथमर्धवत्वमिति इदानीम् आलोचनीयम्। अर्धवद्ग्रहणे नानर्धकस्य इति परिभाषा वर्तते। अयि भोः द्रुधातोः ध्रुधातोश्च णिचि वृद्धौ
आकारः भवति, सः आकारः उरण् रपरः इति सूत्रेण रपरः सन्नेव प्रवर्तते। दार् धार् इत्येव भवति। रेफविहीनः न भवति। अतः दार् धार् इत्यनयोरेव अर्धवत्वम्। केवल दा रूपस्य धा रूपस्य च अर्धवत्वं नास्ति। तत्र प्रणिददाति प्रणिदधाति इत्यादौ दा इत्यस्य अर्धवत्वमस्ति, गुसंज्ञा प्रवर्तते। एवं गुसंज्ञायां नेर्गद नदेत्यादि सूत्रेण नत्वे प्रणिददाति प्रणिदधाति इति रूपयोः सिद्धिः। परन्तु प्रणिधारयति प्रणिधारयति इत्यत्र न चैतौ दाधौ अर्धवन्तौ। अतः अनर्थकयोः अनयोः घुसंज्ञा न भवति। घुसंज्ञायाः अभावे नेर्गद नदेत्यादि सूत्रेण नत्वं न भवति। अनुपसर्गाद्वा इति अन्यत् समाधानवार्तिकम् इदानीम् उच्यते। प्रणिधारयति प्रणिधारयति इत्यादौ दारूपस्य धारूपस्य च घुसंज्ञा कुतो न भवति इत्युक्तौ एकं समाधानम् अर्धवद्ग्रहणेन अनर्धकस्य इत्युक्तं किल। इदानीम् अनुपसर्गाद्वा इति अपरं समाधानं मया उच्यते। तत्र उपसर्गाः क्रियायोगे इति सूत्रेण यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः स्युः इत्युक्तम्। इदानीं प्र नि इति उपसर्गद्वय पूर्वकात् द्रुधातोः ध्रुधातोश्च णिचि वृद्धौ प्रणिधार् इ इति जाते। इदानीं प्रा इत्यस्य उपसर्गत्वं यन्निरूपितं धार् निरूपितं। दार् निरूपितं। नेर्गद नद पत पद इत्यादि सूत्रेण उपसर्गस्थान् निमित्तात् परस्य नेहे नस्य नत्वं विहितम्। तत्र यदि दाधा निरूपित उपसर्गत्वं भवति चेत् प्रा इत्यस्य तदानीमेव नेर्गदनदसूत्रेण नत्वं सिद्धं भवति। अत्र तु प्रणिधारयति प्रणिधारयति इत्यादौ दार् धार् निरूपित उपसर्गत्वमेव वर्तते, न चैतौ दाधौ प्रतिक्रियायोगः। अतः अनुपसर्गात् इत्यपि हेतोः नेर्गदनद पतपदेत्यादि नत्व वारणात् समान शब्द प्रतिषेधः इति वार्तिकं नावश्यकम् इति सिद्धम्। एतावत् पर्यन्तम् अर्धवद्ग्रहणेन अनर्थकस्य इति परिभाषया अनुपसर्गाद्वा इति अन्येन समाधानेन वा प्रणिधारयति प्रणिधारयति इत्यादौ नत्वं वारितं, गुसंज्ञा च वारिता। एवमेव प्रा नि इति उपसर्गद्वय पूर्वकात् डुदाय् दाने इत्यस्मात् धातोः डुधाय् धारणपोषणयोः इत्यस्मात् च धातोः णिचि
अर्तिह्रि व्लीरि क्नूयि क्ष्मायातां पुङ्गणौ इति सूत्रेण पुगागमे प्रनिदाप् इ प्रनिदापि इति जाते तस्मात् लटि तिपि शपि गुणे अयादेशे प्रणिदापयति प्रनिधापयति इति जाते इदानीं विषयः अयं पुगागमानन्तरं दाप् इत्येव अर्थवान् धाप् इत्येव अर्थवान् केवल दारूपस्य केवल धारूपस्य च अर्धवत्वं नास्ति। अर्धवत्वाभावे अत्रस्थ दारूपस्य धारूपस्य च घुसंज्ञायाः अभावे निर्गद नद पत पद इत्यादि सूत्रेण नेः नकारस्य नत्वं कथं भवति इति प्रश्नः वर्तते। अपि च प्रणिधारयति प्रणिधारयति इत्यादौ न चैतौ दाधौ प्रति क्रियायोगः इत्युक्तं किल, एवमेव नाप्येतौ दाधौ प्रति क्रियायोगः। अयि भोः प्रा इत्यस्य उपसर्गत्वं दाप् निरूपितोपसर्गत्वं धाप् निरूपितोपसर्गत्वं न तु दा निरूपितं धा निरूपितं च। एवं च अत्र दारूपस्य धारूपस्य च घुसंज्ञायाः अभावे कथं वा नत्वं सिद्धं भवति, प्रणिदापयति प्रणिधापयति इति इष्टं रूपं कथं वा सिद्धं भवति इति प्रश्नः वर्तते। तत्र इदं समाधानं वार्तिककारैः उक्तं। न वा अर्धवतो ह्यागमस्तद्गुणीभूतस्तद्ग्रहणेन गृह्यते यथान्यत्र इति। इयं परिभाषा यदागम परिभाषा शास्त्रे प्रसिद्धा वर्तते। यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति। यमुद्दिश्य आगमः विहितः सः तद्गुणीभूतः सन् तस्य अवयवत्वेन बोधितः सन् शास्त्रेण आद्यन्तौ टकितौ इत्यादि शास्त्रेण अवयवत्वेन बोधितः सन् सः आगमविशिष्टः तद्ग्रहणेन गृह्यते इति। तत्र उदाहरणं मया प्रदर्श्यते। यथान्यत्र इति वार्तिके उक्तं लवित चिकीर्षित इति। लूय् छेदने इत्यस्मात् धातोः नुल् तृचौ इति सूत्रेण तृच् प्रत्यये लु तृ इति स्थिते आर्धधातुकस्य ड्वलादेः इति सूत्रेण तृच् प्रत्ययस्य इडागमे लु इतृ इति जाते। इदानीं सार्वधातुक अर्धधातुकयोः इति सूत्रेण गुणेन भाव्यं। लु इत्यस्य ऊकारस्य गुणः आवश्यकः। गुणः कथं भवति कदा भवति? सार्वधातुके परे आर्धधातुके परे। अत्र तृच् प्रत्ययः आर्धधातुकप्रत्ययः। यदा इडागमः कृतः इतृ इति आर्धधातुकप्रत्ययः कथं भवति? आर्धधातुकप्रत्ययस्य परत्वाभावे कथं वा गुणः भवति इति प्रश्नः वर्तते। तत्र इदं समाधानं यदागमपरिभाषया उच्यते। तृच् प्रत्ययस्य इडागमः कृतः स च इडागमः तृच् प्रत्ययस्य अवयवत्वेन बोधितः। इडागमः टित् किल, आद्यन्तौ टकितौ इति शास्त्रात् टित्कितौ आद्यन्तावयवौ स्तः इति तेन सूत्रेण उक्तत्वात् अयम् इडागमः तृच् प्रत्ययस्य आर्धधातुकस्य अवयवत्वेन बोधितः। अतः
इत्रु इति आगमविशिष्टः आर्धधातुकरूपेण तृच्प्रत्ययरूपेण गृह्यते। नाम तृच्प्रत्ययरूपत्वम् इत्रु इति आगमविशिष्टे अस्ति। एवञ्च आर्धधातुकस्य परत्वात् गुणः सिद्धो भवति। एवमेव चिकीर्षिता इत्यत्रापि पश्यन्तु, चिकीर्षा इति सन्नन्तशब्दः क्रुञ् धातोः धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रेण सन् प्रत्यये धातोः द्वित्वे अभ्यासकार्ये एवं अनन्तरकार्ये च कृते चिकीर्षा इति सन्नन्तं रूपं निष्पन्नम्। चिकीर्षा इति सन्नन्तस्य सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञायां तस्मात् नुल् तृचौ इति सूत्रेण तृच् प्रत्यये चिकीर्षा तृ इति जाते। आर्धधातुकस्येट् बलादेः इति सूत्रेण तृचः इडागमे चिकीर्षा इत्रु इति जाते। इदानीम् अतो लोपः इति सूत्रेण तत्र अकारस्य लोपः आवश्यकः। अतो लोपः इति सूत्रस्य कोऽर्थः? आर्धधातुकोपदेशकाले यदकारान्तं तस्य आकारस्य लोपः स्यात् इति। अत्र चिकीर्षा इत्रु इत्यवस्थायाम् आर्धधातुकप्रत्ययस्य परत्वं नास्ति। केवलं तृच् प्रत्यय एव आर्धधातुकप्रत्ययः। इत्रु इति कथम् आर्धधातुकप्रत्ययः? आर्धधातुकत्वाभावे कथम् अतो लोपः सिद्धो भवति इत्युक्तौ यदागमन्यायेन तत्र परिहारः वक्तव्यः। तत्र तृचः इडागमः कृतः किल, अतः इत्रु इत्यस्मिन् तृज्रूपत्वम् आर्धधातुकरूपत्वं वर्तते इति कृत्वा आर्धधातुकस्य परत्वात् अतो लोपः इति सूत्रेण अकारस्य लोपो भवति। चिकीर्ष इत्रु चिकीर्षितृ सुबादिकार्ये कृते चिकीर्षिता इति रूपं भवति। एवञ्च यदागमन्यायः अवश्यम् अङ्गीकर्तव्यः अस्मिन् शास्त्रे। प्रकृते प्रणिधारयति प्रणिधारयति इत्यादौ तु अनया परिभाषया घुसंज्ञा प्राप्तिः इति नैव वक्तव्यम्। पश्यन्तु, तत्र द्रुधातोः ध्रुधातोश्च निचि वृद्धौ धार् इ इति सम्पन्नम्। तत्र वृद्ध्यनन्तरम् आकारः रपरः सन् प्रवृत्तः। रेफः आगमो भवतु, कस्य आगमः? दा इत्यस्य आगमो वा धा इत्यस्य आगमो वा? नास्ति, आकारस्य आगमः। अतः तत्र दारि धारि दारूपत्वं धारूपत्वं च नागच्छति। एवञ्च दारूपस्य धारूपस्य च अभावात् यतः आगमविशिष्टे इदानीमेव मया उक्तं, पुनरेकवारं मया स्मार्यते, अयं रेफः दा इत्यस्य अवयवो नास्ति इति। एवञ्च दाधाग्भदाप् इति सूत्रेण घुसंज्ञायाः अप्राप्तौ नत्वं नैव प्राप्तं भवति। प्रणिधारयति प्रणिधारयति इत्यादि रूपाणि सिद्धानि भवन्ति। प्रकृते प्रणिदापयति प्रणिधापयति इत्यादौ तु न दोषः, घुसंज्ञा सिद्ध्यत्येव। तत्र दा धातोः
धा धातोश्च निचि कृते पुगागमे दापि धापि इति संपन्नं दापि धापि अथवा तत्र पुगागमः कस्य अवयवः धातोः अवयवः दा इत्यस्य अवयवः धा इत्यस्य अवयवः अतः दाप् दारूपेण गृह्यते धाप् धारूपेण गृह्यते एवञ्च आगम विशिष्टे दाप् धाप् इत्यनयोः दारूपत्वात् धारूपत्वाच्च दाधाघ्वदापित सूत्रेण घुसंज्ञायां नेर्गदनदा इत्यादि सूत्रेण नत्वं सिद्धं भवति प्रणिदापयति प्रणिधापयति इत्यादि रूपाणि सिद्ध्यन्ति। इदानीम् अस्य पाठ्यस्य अन्ते अयं विचारः क्रियते युक्तं पुनः यत् नित्येषु नाम शब्देषु आगमशासनं स्यात् इति विचारः। अयि भोः नित्याः शब्दाः नित्येषु शब्देषु आगमविधानं कथं युक्तं भवति वा न भवति। नित्येषु शब्देषु कोटस्थैः अविचालिभिः वर्णैः भवितव्यम् अनपायोपजनविकारिभिः आगमश्च नाम अपूर्वः शब्दोपजनः इति भाष्यम्। नित्येषु शब्देषु वर्णाः कीदृशाः भवन्ति कोटस्थैः कोटस्थैः इत्यस्य विवरणम् अविचालिभिः विचालनं यदि भवति अनित्यत्वं भवति अतः अविचालिभिः वर्णैः भवितव्यम्। अविचालिभिः इत्यस्य विवरणम् अनपायोपजन विकारिभिः इति। अपायः मास्तु उपजनः मास्तु विकारः मास्तु लोपः मास्तु उपजनः आगमः मास्तु विकारः आदेशोऽपि मास्तु। यदि एते स्युः तर्हि वर्णाः कथं नित्याः भवितुमर्हन्ति। अतः नित्येषु शब्देषु एतादृशैः वर्णैः भवितव्यम् अनपायोपजन विकारिभिः वर्णैः भवितव्यम्। आगमश्च कीदृशः भवति अपूर्वः शब्दोपजनः उपजायमानः अयम् आगमः। कथं नित्येषु शब्देषु एकस्य वर्णस्य योजनं कथं वा भवितुमर्हति अवयवत्वेन योजनं कथं वा भवितुमर्हति इति प्रश्नः वर्तते। इदानीं भाष्यकारैः इदमुच्यते अयि भोः अधयुक्तं यन्नित्येषु शब्देषु आदेशाः स्युः तत्र इको एणचि इति सूत्रेण इकः यणादेशः उच्यते इकारस्य यकारः तत्रापि किम् इदं युक्तं भवति। एवम् अस्तेर्भूः इति सूत्रेण असधातोः भू इत्यादेशः उच्यते। किं नित्येषु शब्देषु इदं युक्तं। येरुः इति सूत्रेण भवति इत्यत्र गत इकारस्य उकारः आदेशः उच्यते भवतु इति रूपं। किं नित्येषु शब्देषु एते आदेशाः युक्ताः भवन्ति वा। भाष्यकारैः उच्यते बाढं युक्तं। तत्र शब्दान्तरैः यः भवितव्यम् इति तत्र भाष्यकारैः उच्यते। शब्दान्तरे शब्दान्तरस्य प्रतिपत्तिः युक्ता। कथम् एकं वदामि अहम् अस्तेर्भूः इत्यस्य अस् बुद्धि प्रसंगे भू बुद्धिः क्रियते इति। भवति इत्यस्य भवतु इत्यादेशः इकारस्य उकारः इति नास्ति।
नाम भवति शब्द प्रसंगे भवतु शब्दस्य बुद्धिः क्रियते इति। नित्याः शब्दाः आदेशरूपाः बुद्धि उन्मज्जन निमज्जन द्वारेण प्रतिपाद्यन्ते इति। तत्र बुद्धेः उन्मज्जनम् एवं बुद्धेः निमज्जनम् इति। तत्र स्थानिनः आदेशस्य च एतादृश बुद्धि उन्मज्जन निमज्जन स्वीकारात् तत्र आदेशाः भवितुमर्हन्ति, वर्णनित्यत्वभङ्गः नास्ति। तत्र इदानीम् इदं समाधानम् उच्यते, यदा आदेशविषये केवलं बुद्धि उन्मज्जनं केवलं बुद्धि निमज्जनं भवद्भिः उच्यते, एवमेव आगमविषयेपि अस्माभिरुच्यते। आदेशास्तर्हि मे भविष्यन्ति अनागमकानां सागमकाः आदेशाः इति। तत्र लबिता चिकीर्षिता इत्यादौ तृचः इडागमः कृतः किल। किमुच्यते? तृ इत्यस्य इतृ इत्यादेशः। तृबुद्धिप्रसङ्गे इतृबुद्धिः कर्तव्या इति। तत्र यदा वर्णनित्यत्वभङ्गः शब्दनित्यत्वभङ्गः नास्ति, आगमविषयेपि तथैव शब्दनित्यत्वभङ्गः नास्ति। सर्वे सर्वपदादेशाः दाक्षीपुत्रस्य पाणिनेः एकदेशविकारेः नित्यत्वं नोपपद्यते इति तत्र उक्तमस्ति। सर्वे आगमाः सर्वपदादेशाः सिद्धान्ते व्याकरणशास्त्रे, यतः एकदेशविकारः यदि उच्यते तर्हि शब्दनित्यत्वं नोपपद्यते इति। एवञ्च नित्येषु शब्देषु आगमशासनं युक्तमेव इति सिद्धान्तः।